श्रीविष्णुस्तुति पारं परं विष्णुर्पार पारः परः परेभ्यः परमार्थरूपी स ब्रह्म पारः परपारभूतः परः परणामपि पारः स कारणं कारणतस्ततोऽपि तस्यापि हेतुः परहेतुः कारेषु चैवं सह कर्मकर्तृरूपैर्शेषैर्वतीह सर्वं ब्रह्म प्रभुर्ब्रह्म स सर्वभूतो ब्रह्म प्रजानां परिच्युतोऽसौ ब्रह्माव्ययं नित्यमजं स विष्णुर्पश्चाद्यैरखिलैरसङ्गिः ब्रह्माक्षरमजं नित्यं यथा असौ पुरुषोत्तमः तथा रागादयो दोषाः प्रयान्तु प्रशमम् एतद्ब्रह्म पराख्यं वै संस्तवं परमं जपम् अवाप परमां सिद्धिं स तमाराध्य केशवम् इमं स्तवं यः पठति शृणुयाद्वपि नित्यशः स कामदोषैरखिलैर्मुक्तः प्राप्नोति वाञ्छितम् सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षः स्थलकौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजम् श्री सत्यनारायण अष्टकम् आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे सर्वदा लोककल्याणपारायणं देवगोविप्ररक्षार्थ सद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे दक्षिणे यस्य गंगा शुभा शोभते राजते सारमा यस्य वामे सदा यः प्रसन्नाननो भाति भव्यश्च तं सत्यनारायणं विष्णुमीशं भजे संकटे संगरेयं जनः सर्वदा स्वात्मविनाशनाय स्मरेत् पीडितः पूर्णकृत्यो भवेद् यत्प्रसादच्च तं सत्यनारायणं विष्णुमीशं भजे वाञ्छितं दुर्लभं यो ददाति प्रभुः साधवे स्वात्मभक्ताय भक्तिप्रियः सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे ब्राह्मणः साधुवैश्यश्च तुङ्गध्वजो ये अभवन्विश्रुता यस्य भक्त्यामराः लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे येन चाब्रह्म बालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत् भक्तिभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्मुनीन्द्रार्चितं पुत्रपौत्रादि सर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मुदाय त्रिसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निना इंधनानि शुष्काणि सर्वाणि वै श्री सत्यनारायणाष्टकं सम्पूर्णम्। ओम अस्य श्रीराम रक्षा स्तोत्र मंत्रस्य बुधकौशिक ऋषिः श्री सीतारामचंद्रो देवता
अनुष्ठुप् छन्दः सीताशक्तिः श्रीमद्हनुमानकीलकम् श्रीरामचन्द्र प्रीत्यर्थे रामरक्षा स्तोत्रजपे विनियोगः। ध्यानम् ध्यायेदाजानुबाहुं धृतशरधनुसम्बद्धपद्मासनस्थं पीतं वासोवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीतामुखकमलमिल्लल्लोचननीरदाभम् नानालङ्कारदीप्तं दहतमुरुजटामण्डलं रामचन्द्रम्। स्तोत्रम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पल श्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं सासितृढधनुर्बाण पाणिं नक्तं चरान्तकं स्वलीलया जगत्त्रातुम् आविर्भूतमजं विभुं रामरक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदां शिरो मे राघवः पातु बालं दशरथात्मजः कौसल्ययो दृशो पातु विश्वामित्रप्रियः श्रुति घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धो दिव्यायुधः पातु भुजो भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जामदग्न्यजित मध्यं पातु करध्वंसी नाभिं जाम्बवद्धाश्रयः सुग्रीवे साकटिं पातु शक्तिनी हनुमत्प्रभुः उरुरघुत्तमः पातु रक्षाकुलः विनाशकृत जानुनी सेतुकृत् पातु जङ्घे दशमुखान्तकः पादो विभीषण श्रीदः पातु रामो अखिलं वपुः। एतां रामबलोपेतां रक्षां या सुकृती पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत्। पातालभूतलव्योम चारिणश्चद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनाभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्मुक्तिं च विन्दति। जगज्जयत्रेकमन्त्रेण रामनाम्नाभिरक्षितं या कण्ठे धारयेत्तस्य करस्थाः सर्वसिद्धयः। वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् आव्याहताज्ञः सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा स्वप्ने राम रक्षामि मामरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामः स्त्रीलोकानां रामः श्रीमान् सनः प्रभुः। तरुणो रूपसम्पन्नो सुकुमारो महाबलो पुण्डरीकविशालाक्षो चीरकृष्णाजिनाम्बरो फलमूलाशिनो दान्तो तापसो ब्रह्मचारिणो पुत्रो दशरथस्यतो भ्रातरो रामलक्ष्मणो शरण्यो सर्वसत्त्वानां श्रेष्ठो सर्वधनुष्मतां रक्षाकुलनिहन्तारो त्रायेतां नो रघुत्तमो। आत्सज्य धनुषा विशुस्पृशा वच्चया शुगनिसङ्गसङ्गिनो रक्षणाय मम रामलक्षणावग्रत् पति सदैव गच्छतां। सन्नद्धा कवची खड्गी चापबाणधरो युवा गच्छन्मनोरथो अस्माकं रामः पातु स लक्ष्मणः। रामो दाशरथिः शूरो लक्ष्मणो अनुचरो बली काकुत्सः पुरुषः पूर्णः कौसल्ययो रघुत्तमः। वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् प्रमेयपराक्रमः। इत्येतानि जपेन्नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः। रामं दूरवादलश्यामं पद्माक्षं पीतवासमं स्तुवन्ति नाभिर्दिव्यैर्न ते संसारिणो नराः। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्सं करुणार्णवं
गुणनिधं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तिमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम। श्रीरामचन्द्र चरणौ मनसा स्मरामि श्रीरामचन्द्र चरणौ वचसा गृह्णामि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र चरणौ शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुः नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे जतुजनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम् आपदां पारतारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। भर्जनं भवबीजानामर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमह्ये सदा विजयते रामं रमेशं भजे। रामेणाभिहता निशाचरचमु रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं रामस्य दासोऽम्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर। श्रीराम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने। इति श्रीबौधिकमुनिविचरितं श्रीरामरक्षास्तोत्रं सम्पूर्णम्। श्रीराम जय राम श्रीराम जय राम जय जय राम श्रीराम जय राम जय जय राम श्रीराम जय राम जय जय राम। श्री सीतारामचंद्राभ्यां नमः। श्री लक्ष्मी नारायण हृदय स्तोत्रम्। ओम नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोस्तुते नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोस्तुते नारायणः परं धामं ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोस्तुते नारायणः परो वेद्यः विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायण नमोस्तुते नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणाद् इन्द्रो नारायण नमोस्तुते रविर्नारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोस्तुते नारायण उपास्यः स्याद्गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोस्तुते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सेवो नारायणः शुद्धो नारायण नमोस्तुते। अथ प्रार्थना दशकम्। नारायण त्वमेवासि दहराख्ये हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसा धृत्वा जपामि जनपावनं नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्थकृद्भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैकपरिकल्पितं दृष्टानमात्रेण सा वै सर्वार्थकारिणी त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शय न मे त्वदन्यत्रातास्ति त्वदन्यत्र हि दैवतं
त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं यावत् सांसारिको भावो मनस्थो भावतात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो। पापिनाम् अहमेव अग्रो दयालूनां त्वमग्रडीः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये अहं नैव स्रष्टश्चेन्न स्यात् तव दयालुता कामयो वा न स्रष्टश्चेत् दोषैधस्य वृथोदयः पापसङ्गपरिश्रान्तः पापात्मा पापरूपधृत् त्वदन्यः कोऽत्र पापेभ्यः त्रातास्ति जगति तले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव सर्वं मम देवदेव। प्रार्थनादशकं चैव मूलाष्टकमतः परः य पठेत् शृणुयान् नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेत् तद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः कुद्धति सर्वथा। जपेद्यः सङ्कलीकृत्य सर्वाभीष्टं वाप्नुयात् नारायणस्य हृदयमादौ जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत् पुनर्नारायणं जाप्यं सङ्कलीकरणं भवेत्। एवं मध्ये द्विवारेण जपेत् सङ्कलितं तु तत् लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं तद्वज्जपादिकं कुर्यादेत् सङ्कलितं शुभं सर्वान् कामान् वाप्नोति आदिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान्न सर्वत्र प्रकाशयेति इति गुहितमं शास्त्रं प्राप्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत् साधये सुधीः यत्र एतत् पुस्तकं तिष्ठे लक्ष्मीनारायणात्मकम्। भूतपैशाच वेताल भवं नैव तु सर्वदा लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधीः भृगुवारे च रात्रौ च पूजयेत् पुस्तकद्वयं सर्वथा सर्वदा सत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधनान् लोके धन्यो भवति तत्त्वतः इत्यथर्वरहस्ये उत्तरभागे नारायणहृदयं सम्पूर्णम्। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तु ते नारायणः परं धामं ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोऽस्तु ते नारायणः परो वेद्यः विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायण नमोऽस्तु ते नारायणाद्विधिर्जातो जातो नारायणाद् भवः जातो नारायणाद् इन्द्रो नारायण नमोऽस्तु ते रविर्नारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते नारायण उपास्यः स्याद्गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सेवो नारायणः शुद्धो नारायण नमोऽस्तु ते। अथ प्रार्थना दशकं नारायण त्वमेवासि गहराख्ये हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसा धृत्वा जपामि जनपावनं नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्थकृद्भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैकपरिकल्पितं दृष्टानमात्रेण सा वै सर्वार्थकारिणी त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शय तमे त्वदन्यत्रातास्ति त्वदन्यत्र हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं यावत् सांसारिको भावो मनस्थो भावतात्मकः तावत् सिद्धिर्भवेत् साध्या
सर्वथा सर्वदा विभो। पापिनाम् अहमेव अग्रो दयालूनां त्वमग्रडीः। दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रयेऽहं नैव सृष्टश्चेन्न स्यात्तव दयालुता। कामयो वा न सृष्टश्चेद् दोषैधस्य वृथोदयः। पापसङ्गपरिश्रान्तः पापात्मा पापरूपधृत्। त्वदन्यः कोऽत्र पापेभ्यः त्रातास्ति जगति तले। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव सर्वं मम देवदेव। प्रार्थनादशकं चैव मूलाष्टकमतः परः य पठेत् शृणुयान् नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेत् तद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं। लक्ष्मीः कुद्धति सर्वथा जपेद्यः सङ्कलीकृत्य सर्वाभीष्टं वाप्नुयात्। नारायणस्य हृदयमादौ जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत्। पुनर्नारायणं जाप्यं सङ्कलीकरणं भवेत्। एवं मध्ये द्विवारेण जपेत् सङ्कलितं तु तत् लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं। तद्वज्जपादिकं कुर्यादेत् सङ्कलितं शुभं सर्वान् कामान् वाप्नोति आदिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान्न सर्वत्र प्रकाशयेति इति गुहितमं शास्त्रं प्राप्तं ब्रह्मादिकैः पुरा। तस्मात् सर्वप्रयत्नेन गोपयेत् साधये सुधीः यत्र तत् पुस्तकं तिष्ठे लक्ष्मीनारायणात्मकम्। भूतपैशाच वेताल भवं नैव तु सर्वदा लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधीः। भृगुवारे च रात्रौ च पूजयेत् पुस्तकद्वयं सर्वथा सर्वदा सत्यं गोपयेत् साधयेत् सुधीः। गोपनात् साधनान् लोके धन्यो भवति तत्त्वतः इत्यथर्वरहस्ये उत्तरभागे नारायणहृदयं सम्पूर्णम्। श्रीगोविन्ददामोदरस्तोत्रम्। करारविन्देन पदारविन्दं मुखारविन्दे विनिवेशयन्तं वटस्य पत्रस्य पुटे शयानं बालं मुकुन्दं मनसा स्मरामि। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। जिह्वे पिबस्वामृतमेतदेव गोविन्द दामोदर माधवेति। विक्रेतुकामाखिल गोपकन्या मुरारिपादार्पितचित्तवृत्तिः दध्यादिकं मोहवशादवोचत् गोविन्द दामोदर माधवेति। गृहे गृहे गोपवधूकदम्बा सर्वे मिलित्वा संवाप्य योगम् पुण्यानि नामानि पठन्ति नित्यं गोविन्द दामोदर माधवेति। सुखं शयानानिलये निजे अपि नामानि विष्णोः प्रवदन्ति मर्त्याः ते निश्चितं तन्मयतां व्रजन्ति गोविन्द दामोदर माधवेति। जिह्वे सदैवं भज सुन्दराणि नामानि कृष्णस्य मनोहराणि समस्तभक्तार्तिविनाशनानि गोविन्द दामोदर माधवेति। सुखावसाने इदमेव सारं दुःखावसाने इदमेव गेयं देहावसाने इदमेव जाप्यं गोविन्द दामोदर माधवेति। जिह्वे रसज्ञे मधुरप्रिये त्वं सत्यं हितं त्वां परं वदामि अवर्णयेथा मधुराक्षराणि गोविन्द दामोदर माधवेति।
त्वामेव याचे मम देहि जिह्वे समागते दण्डधरे कृतान्ते वक्तव्यमेवं मधुरं सुभक्त्या गोविन्द दामोदर माधवेति। श्रीकृष्ण राधा वर गोकुलेश गोपाल गोवर्धननाथ विष्णु जिह्वे पिबस्वामृतमेत देव गोविन्द दामोदर माधवेति गोविन्द दामोदर माधवेति। बोलिए गोविंद भगवान की जय हो। श्रीरामोष्टरशतनाम स्तोत्रम। श्रीराघवं दशरथ आत्मजं प्रमेयं सीतापतिं रघुकुल अन्वयरत्नदीपम् आजानबाहुम् अरविन्ददलायताक्षं रामं निशाचर विनाशकरं नमामि। श्रीरामो रामभद्रश्च रामचन्द्रश्च शाश्वतः राजीवलोचनः श्रीमानः राजेन्द्रो रघुपुङ्गवः जानकीवल्लभो जयत्रो जितामित्रो जनार्दनः विश्वामित्रप्रियो दान्तः शरणत्राणतत्परः वालिप्रमथनो वाग्मी सत्यवाक् सत्यविक्रमः सत्यव्रतो व्रतधरः सदा हनुमद आश्रितः कौसलेयः खरध्वंसी विराधवधपण्डितः विभीषणपरित्राता हरकोदण्डखण्डनः सप्ततालप्रभेत्ता च दशग्रीवशिरोहरः जामदग्निमहादर्प दलनस्ताटकान्तकः वेदान्तसारो वेदात्मा भवरोगस्य भेषजं दूषणत्रिशिरो हन्ता त्रिमूर्तिस्त्रिगुणात्मकः त्रिविक्रमस्त्रिलोकात्मा पुण्यचारित्रकीर्तनः त्रिलोकरक्षको धन्वी दण्डकारण्यकर्तनः अहल्याशापशमनः पितृभक्तो वरप्रदः जितेन्द्रियो जितक्रोधो जितामित्रो जगद्गुरुः ऋच्छवानरसङ्घाती चित्रकूटसमाश्रयः जयन्तत्राणवरदः सुमित्रापुत्रसेवितः सर्वदेवादिदेवश्च मृतवानरजीवनः मायामारीचहन्ता च महादेवो महाभुजः सर्वदेवस्तुतः सौम्यो ब्रह्मण्यो मुनिसंस्तुतः महायोगो महोदारः सुग्रीवेप्सितराज्यदः सर्वपुण्याधिकफलः स्मृतसर्वागनाशनः अनादिरारिपुरुषः महापुरुषः एव च पुण्योदयो दयासारः पुराणपुरुषोत्तमः स्मितवक्त्रो स्मिताभासी पूर्वभाषी च राघवः अनन्तगुणगम्भीरो धीरोदात्तगुणोत्तमः मायामानुषचारित्रो महादेवादिपूजितः सेतुकृज्जित्वारीशः सर्वतीर्थमयो हरिः श्यामाङ्गः सुन्दरः शूरः पीतवासा धनुर्धरः सर्वयज्ञाधिपो यञ्च जरामरणवर्जितः शिवलिङ्गप्रतिष्ठाता सर्वापगुणवर्जितः परमात्मा परं ब्रह्म सच्चिदानन्दविग्रहः परं ज्योतिः परं धाम पराकाशः परात्परः परेशः पारणः पारः सर्ववेदात्मकः परः इति श्रीपद्मपुराणे उत्तरे खण्डे श्रीरामोष्टरशतनाम स्तोत्रम संपूर्णम। बोलिए सियावर रामचंद्र भगवान की जय हो। श्री हनुमंतलाल की जय हो। अथ श्री विष्णु सहस्रनाम स्तोत्रम। यस्य स्मरणमात्रेण जन्म संसार बंधनात् विमुच्यते नमस्तस्यै विष्णवे प्रभविष्णवे नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेभ्यभाषत। युधिष्ठिर उवाच किमैकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषा सततोत्थितः।
तमेव चार्चयन् नित्यं भक्त्या पुरुषं व्ययं ध्यायन् स्तुवन् नमस्यंश्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मो अधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चनेन नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मंगलानां च मंगलं दैवतं देवतानां च भूतानां यो अव्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंस् प्रलयं यान्ति पुनरेव युगच्छये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रम मे शृणुपापभयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ओम विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृद भूतभृद भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो अक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थाणुर्भूतादिर्निधरव्ययः संभवो भावनो भरता प्रभवः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्ट्वा स्तविष्टः स्तविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षा प्रतर्दनः प्रभूतस्त्रिककुब्धां पवित्रं मंगलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धि सर्वादिरच्युतः वृषा कपिर्मेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमनाः सत्यः समात्मा संमितः समः अमोघा पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतः स्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविद्व्यङ्गो वेदांगो वेदवित् कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दष्टः चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुर्मोघा शुचिरुर्जितः उपेन्द्रो वामनः प्रांशुर्मोघा शुचिरुर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् मेयात्मा महादृधक् महेश्वासो महीभरता श्रीनिवासा सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दां पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभा सुतपाः पद्मनाभा प्रजापतिः अमृत्युः सर्वद्रक सिंहः संधाता संधिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो अनिमिषः सृग्वी वाचस्पतिरुदारधीः अग्रडीर्ग्रामणीः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृत्तः संप्रमर्दनः अहः संवर्तको वह्निर्निलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वद्रग विश्वभुग विभुः सत्कर्ता सत्कृतः साधुर्जन्नुर्नारायणो नरः असंख्येयो अप्रमेयात्मा विशिष्टा सृष्टकृच्छुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदा सिद्धसाधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोधरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः
सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः सिपिविष्टः प्रकाशनः ओजस्तेजोदुतिधरः प्रकाशात्मा प्रतापनः ऋद्धः स्पष्टाक्षरो मंत्रश्चंद्रांशुर्भास्करद्वितीयः अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्म पराक्रमः भूतभव्य भवन्नाथः पवनः पावनो अनलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः भूतभव्य भवन्नाथः पवनः पावनो अनलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृत युगावर्तो नैकमायो महाशनः अदृश्यो अव्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो अविशिष्टः शिष्टेष्टः शिखण्डी नवसो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्धधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत् महरिद्धरिद्रो वृद्धात्मा महाच्छो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विच्छरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मितासनः उद्भवाचो बडो देवः श्रीगर्भः परमेश्वरः करणमकारणमकर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परिद्धः परम स्पष्टस्तुष्टः पुष्टः सुवेक्षणः रामो विरामो विरजो मार्गो नेयो नयो अनयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्म विदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः प्रतुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोच्छजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजं व्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विणः स्थविष्टो अभूर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञ इज्यो महेशस्य क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रता सुमुखा सूक्ष्मः सुघोषा सुखदा सुहृत् मनोहरो जित्क्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुभ धर्मकृत धर्मी सदसच्छरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद् भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो अमृतपः सोमः पुरुजित् पुरुषोत्तमः विनयो जयः सत्यसन्धो दासार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो अमितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयो अन्तकः अजो महारः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्थिदिशाध्यक्षो महाशृङ्गः कृताङ्कृतो महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गो अजितः कृष्णो दृढः सङ्कर्षणो अच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्ड परशुर दारुणो द्रविडप्रद दिविस्प्रकः सर्वदृग्व्यासो वाचस्पतिर्योनिजः त्रिसामासामगहसां निर्वाणं भेषजं भिषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणं शुभाङ्गः शान्तिदा स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाश्चो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवच्छाः श्रीवासः श्रीपतिः श्रीमतां वरः श्रीदः श्रीशः श्रीनिवासः
श्रीनिधि श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वच्छः स्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः उदीर्णः सर्वतश्चक्षुर्निशः शाश्वतः स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिस्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो अप्रतिरथः प्रद्युम्नो अमितविक्रमः कालनेमिनिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामिकान्तः कृतागमः अनिर्देश्य वपुर्विष्णुर्वीरो अनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरणामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो अनलः दर्पः दर्पदो दृप्तो दुर्धरो अथ पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिर्व्यक्तः शतमूर्तिः शताननः एको नैकः सबः कं किं यत्तत्पद्मनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगश्चन्दनांगदी वीरः विषमः शून्यो घृतासीरः चलश्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजोव्रसो द्युतिधरः सर्वशस्त्रभृतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशंगो गदाग्रजः चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवा सुन्दरः सुन्दो रत्ननाभा सुलोचनः अर्को वाजसनः शृंगी जयन्तः सर्वविजयी सुवर्णबिन्दुरच्छोभ्य सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधि कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो अनिलः अमृतासो अमृतवपु सर्वज्ञः सर्वतोमुखः सुलभः सुव्रता सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधोदुम्बरो अश्वत्थश्चाडूरान्ध्रणिसूदनः सहस्रार्चिः सप्तजिह्वः सप्तयदाः सप्तवाहनः अमूर्तिरनगो अचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृशः स्थूलो गुरुर्निर्गुणो महान् अधृतः स्वधृतः स्वास्यः प्रागवंशो वंशवर्धनः बारकृतकथितो योगी योगीशाक सर्वकामदः आश्रमः श्रमणः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डोदम जितादमः अपराजितः सर्वसहो नियन्ता नियमो अयमः सत्त्ववान् सात्विकः सत्यः सत्यधर्म परायणः अभिप्रायः प्रियारो अरहः प्रियकृतप्रीतिवर्धनः विहाय स गतिर्ज्योतिः शुचिरुर्जित हुतभुग् विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनंतो हुतभुग्भोक्ता सुखदो नैकजो अग्रजः अनिर्भिडः सदामर्षि लोकाधिष्ठानमुद्भुतः सनातनतमः कपिलः कपिरप्ययः स्वस्तितः स्वस्तिकृत स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः रौद्रः कुण्डली चक्री विक्रमयोर्जित्सासनः शब्दातिगः शब्दसाहसशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः छमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवना पर्यवस्थितः अनन्तरूपो अनन्तशीर्जितमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो अधाता पुष्पः सः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणव्रत प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा
जन्ममृत्युजरातिगः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभ्रद यज्ञकृद यज्ञी यज्ञभुग् यज्ञसाधनः यज्ञान्तकृद यज्ञगुह्यमन्नमन्नाद एव च। आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकी नंदनः स्रष्टा क्षितिसा पापनाशनः शङ्खब्रह्मनन्दकी चक्री सारंगधनवा गदाधरः ऋताङ्गपाणिरचोभ्यः सर्वप्रहरणायुध ॐ नम इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानां शेषेण प्रकीर्तितं य इदं शृणुयान्नित्यं यश्चापि परकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोऽमुत्रेह च मानवः वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धन समृद्धः स्यात् शूद्रः सुखं वाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामान् वाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमानः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भव्यत्तरोगोदुतिम्मान बलरूपगुणान्वितः रोगार्तो मुच्यते रोगाद् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गान्यतितरत्याशु पुरुषः पुरुषोत्तमः स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानामशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं स्तवं धियान श्रद्धा भक्ति समन्वितः युज्येतात्मसुखच्छान्ति श्रीधति स्मृति कीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे दौह स चन्द्रार्क नक्षत्रा खं दिशो भूर्महोदधिः वासुदेवस्य वीरेण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयचोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वगमानामाचारः प्रथमं परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जंगमा जंगम चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा सांख्यं विद्या शिल्पादि कर्म च वेदाः शास्त्राणि विज्ञानमेतत्सर्वजनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्येकशः त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुग्व्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद्य इच्छेत् पुरुषः श्रेयं प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् ॐ तत्सदिति श्रीमहाभारते षट्शास्त्रायां संहितायां वैयासिक्यामानुशासनिके पर्वणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रं हरि ओं तत्सत् हरि ओं तत्सत् हरि ओं तत्सत् हरि ओं तत्सत्। बोलिए श्री विष्णु भगवान की जय हो। जगत जननी माता महालक्ष्मी की जय हो। जय जय श्रीमन्नारायण। श्री दशावतार स्तोत्रम। प्रलयपयोधिजले धृतवानसि वेदं विहितवहित्रचरित्रं खेदं केशवधृतमीन शरीर जय जगदीश हरे। छितरति विपुलतरे तव तिष्ठति पृष्ठे धरणि धरण किडचक्र गरिष्ठे केशवधृत कच्छप रूप
जय जगदीश हरे। केशव धृत कच्छप रूप जय जगदीश हरे। वसति दसन शिखरे धरणी तव लग्ना, शशि कलंक कलेव निमग्ना। केशव धृत शूकर रूप जय जगदीश हरे। केशव धृत शूकर रूप जय जगदीश हरे। तव कर कमल वरे नखम अद्भुत श्रृंगम, दलित हिरण्य कशिपु तनुभृंगम। केशव धृत नर हरि रूप जय जगदीश हरे। केशव धृत नर हरि रूप जय जगदीश हरे। छलयसि विक्रमणे बलिमद्भुत वामन, छलयसि विक्रमणे बलिमद्भुत वामन। पदनख नीर जनित जन पावन, पदनख नीर जनित जन पावन। केशव धृत वामन रूप जय जगदीश हरे। क्षत्रिय रुधिरमये जगद पगत पापम, स्न पयसि पयसि शमित भवतापम। केशव धृत भृगुपति रूप जय जगदीश हरे। केशव धृत भृगुपति रूप जय जगदीश हरे। वितरसि दिक्षुरणे दिक्पति कमनीयम, वितरसि दिक्षुरणे दिक्पति कमनीयम। दशमुख मौलि बलिम रमणीयम, दशमुख मौलि बलिम रमणीयम। केशव धृत रघुपति वेश जय जगदीश हरे। वहसि वपुसि विशदे वसनम जलदाभम, हलहति भीति मिलित यमुनाभम, हलहति भीति मिलित यमुनाभम। केशव धृत हलधर रूप जय जगदीश हरे। निंदसि यज्ञ विधेरः श्रुति जातम, सदय हृदय दर्शित पशुघातम। केशव धृत बुद्ध शरीर जय जगदीश हरे। केशव धृत बुद्ध शरीर जय जगदीश हरे। म्लेच्छ निवह निधने कलयसि करवालम, धूमकेतुमिव किमपि करालम। केशव धृत कल्कि शरीर जय जगदीश हरे। केशव धृत कल्कि शरीर जय जगदीश हरे। श्री जय देव कावेरिद मुदित मुदारम, शृणु सुखदम शुभम भवसारम। केशव धृत दश विध रूप जय जगदीश हरे। केशव धृत दश विध रूप जय जगदीश हरे। श्री दशावतार स्तोत्रम। प्रलय पयोधि जले धृतवानसि वेदम, विहित वहित्र चरित्रम खेदम। केशव धृत मीन शरीर जय जगदीश हरे। छितरति विपुल तरे तव तिष्ठति पृष्ठे, धरणि धरण किड़ चक्र गरिष्ठे। केशव धृत कच्छप रूप जय जगदीश हरे। केशव धृत कच्छप रूप जय जगदीश हरे। वसति दसन शिखरे धरणी तव लग्ना, शशि कलंक कलेव निमग्ना। केशव धृत शूकर रूप जय जगदीश हरे। केशव धृत शूकर रूप जय जगदीश हरे। तव कर कमल वरे नखम अद्भुत श्रृंगम, दलित हिरण्य कशिपु तनुभृंगम। केशव धृत नर हरि रूप जय जगदीश हरे। केशव धृत नर हरि रूप जय जगदीश हरे। छलयसि विक्रमणे बलिमद्भुत वामन, छलयसि विक्रमणे बलिमद्भुत वामन।
पदनख नीर जनित जन पावन, पदनख नीर जनित जन पावन, केशव धृत वामन रूप जय जगदीश हरे। क्षत्रिय रुधिरमये जगद पगत पापम, स्न पयसि पयसि शमित भवतापम, केशव धृत भृगुपति रूप जय जगदीश हरे। केशव धृत भृगुपति रूप जय जगदीश हरे। वितरसि दिक्षुरणे दिक्पति कमनीयम, वितरसि दिक्षुरणे दिक्पति कमनीयम, दशमुख मौलिबलिं रमणीयं, दशमुख मौलिबलिं रमणीयं, केशव धृत रघुपति वेश जय जगदीश हरे। वहसि वपुसि विशदे वसनं जलदाभं, हलहति भीति मिलित यमुनाभं, हलहति भीति मिलित यमुनाभं, केशव धृत हलधर रूप जय जगदीश हरे। निंदसि यज्ञ विधेरः श्रुति जातं, सदय हृदय दर्शित पशुघातं, केशव धृत बुद्ध शरीर जय जगदीश हरे। केशव धृत बुद्ध शरीर जय जगदीश हरे। म्लेच्छ निवह निधने कलयसि करवालं, धूमकेतुमिव किमपि करालं, केशव धृत कल्कि शरीर जय जगदीश हरे। केशव धृत कल्कि शरीर जय जगदीश हरे। श्री जय देव कावेरिद मुदित मुदारम, शृणु सुखदं शुभं भवसारम, केशव धृत दश विध रूप जय जगदीश हरे। केशव धृत दश विध रूप जय जगदीश हरे।